नमस्ते रुद्रभङ्ग्यबहुतो सजिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजलब्जाजातपतजानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बराय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूते वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय धन्वने बाहुभ्यामुतते नमः जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजलब्जाजातपतजानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बराय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूते वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजलब्जाजातपतजानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बराय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूते वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय ॐ नमस्ते रुद्रभङ्ग्यबहुतो सजिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजलब्जाजातपतजानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बराय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूते वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय